श्रीहयग्रीवस्तोत्रम् श्रीमान् वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदि ज्ञानानंदमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां अयग्रीवमुपास्महे ज्ञानानंदमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां अयग्रीवमुपास्महे स्वतःसिद्धं शुद्धस्फटिकमणिभोवृत्प्रतिभटम् सुधा सद्रीचीभिर्द्युतिभिरवदात त्रिभुवनम् अनन्तैस्त्रय्यन्तैरनुविहितहेषा हलहलम् हताशेषावद्यं हयवदनमीडीमहिमहः समाहारस्साम्नां प्रतिपदमृचां धामयजुषा लयः प्रत्यूहानां लहरिविदतिर्बोधजलदेः कथा दर्पक्षुभ्यत् कथककुलकोलाहलभवम् हरद्वन्तर्ध्वान्तं हयवदनहेषाहलहलः प्राची सन्ध्या काचिदन्तर्निशायाः प्रज्ञादृष्टेरञ्जनश्रीरपूर्वा वक्त्री वेदान् भातु मे वाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः विशुद्धविज्ञानघनस्वरूपम् विज्ञानविश्राणनबद्धदीक्षम् दयानिधिं देहभृतां शरण्यम् देवं हयग्रीवमहं प्रपद्ये अपौरुषेयैरपि वाक्प्रपञ्चैः अद्यापि ते भूतिमदृष्टपारा सुवन्नगं मुग्धयिति त्वयैव कारुण्यतो नाथ कटाक्षणीयः दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासनधर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः मन्दो भविष्यन्नियतं विरिञ्चः वाचां निधे वञ्चितभागधेयः दैत्यापनीतां दययैव भूयोऽपि अध्यापयिष्यो निगमान्न चेत्त्वम् वितर्कडोलां व्यवधूय सत्त्वे बृहस्पतिं वर्तयसे यतस्त्वम् तेनैव देवत्रिदशेश्वराणाम् अस्पृष्टडोलायितमाधिराज्यम् अग्नौ समित्तार्चिषि सप्ततन्तोः आतस्थिवान्मन्त्रमयं शरीरम् अखण्डसारैरहिषां प्रदानैः आप्यायनं व्योम सदां विदत्से यन्मूलमीदृक् प्रतिभाति तत्त्वम् यामूलमाम्नाय महाद्रुमाणा तत्त्वेन जानन्ति विशुद्धसत्त्वाः तामक्षरामक्षरमातृकान्ते अव्याकृताद्व्याकृतवानसि त्वम् नामानि रूपाणि च यानि पूर्वम् शंसन्ति तेषां चरमां प्रतिष्ठा वागीश्वरत्वां त्वदुपज्ञवाचः मुग्धेन्दुनिष्यन्दविलोभनीया मूर्तिं तवानन्दसुधा प्रसूतिं विपश्चितश्चेतसि भावयन्ते वेलामुदारामिव दुग्धसिन्धोः मनोगतं पश्यति यः सदा त्वां मनीषिणां मानसराजहंसम् स्वयं पुरो भावविवादभाजः
किं कुर्वते तस्य गिरो यतार्घम् अपि क्षणार्धम् कलयन्ति ये त्वा आप्लावयन्तम् विशदैर्मयूखैः वाचाम् प्रवाहैरनिवारितैस्ते मन्दाकिनीम् मन्दयितुम् क्षमन्ते स्वामिन् भवध्यानसुदाभिषेकात् वहन्ति धन्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गेष्विवानन्दथुमङ्कुरन्तम् स्वामिन् प्रतीचा हृदयेन धन्याः त्वध्यानचन्द्रोदयवर्धमानम् अमान्तमानन्दपयोधिमन्तः पयोभिरक्ष्णाम् परिवाहयन्ति स्वैरानुभावास्त्वदधीनभावाः समृद्धवीर्यास्त्वदनुग्रहेण विपश्चितो नाथ तरन्ति माया वैहारिकीम् मोहनपिञ्चिकान्ते प्राङ्निर्मितानाम् तपसाम् विपाकाः प्रत्यग्रनिःश्रेयससम्पदो मे समेधिशीरम् स्तवपादपद्मे सङ्कल्पचिन्तामणयः प्रणामाः विलुप्तमूर्धन्यलिपिक्रमाणाम् सुरेन्द्रचूडापदलालितानाम् त्वदङ्घ्रिराजीवरजःकणानाम् भूयान्प्रसादो मयिनाथ भूयात् परिस्फुरन्नो पुरचित्रभानुप्रकाशनिर्धूततमोऽनुषङ्गा पदद्वयीन्ते परिचिन्महेन्तः प्रबोधराजीव विभातसन्ध्या त्वत्किङ्करालङ्करणोचितानाम् त्वयैव कल्पान्तरपालितानाम् मञ्जुप्रणादम् मणिनो पुरम् ते मञ्जूषिकाम् वेदगिराम् प्रतीमः सञ्चिन्तयामि प्रतिभादशास्थान् सन्दुक्षयन्तम् समयप्रदीपान् विज्ञानकल्पद्रुमपल्लवाभम् व्याख्यानमुद्रामधुरम् करन्ते चित्ते करोमि स्फुरिताक्षमालम् सव्येतरम् नाथकरम् त्वदीयम् ज्ञानामृतोदञ्चनलम् पटानाम् लीलाघटीयन्त्रमिवाश्रितानाम् प्रबोधसिन्धोररुणैः प्रकाशैः प्रवाळशङ्खातमिवोद्वहन्तम् विभावये देव सपुस्तकम् ते वामम् करम् दक्षिणमाश्रितानाम् तमांसि भित्त्वा विशदैर्मयूखैः सम्प्रीणयन्तम् विदुषश्चकोरान् निशामये त्वाम् नवपुण्डरीके शरद्धने चन्द्रमिव स्फुरन्तम् दिशन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचराकटाक्षाः श्रोत्रेषु पुंसामृतम् क्षरन्तीम् सरस्वतीम् संश्रितकामधेनुम् विशेषवित्पारिषदेषु नाथ विदग्धगोष्ठी समराङ्गणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिग्वाग्रसिंहासनमभ्युपेयाः त्वाम् चिन्तयन् त्वन्मयताम् प्रपन्नः त्वामुद्घृणन् शब्दमयेन धाम्ना स्वामिन् समाजेषु समेधिशीय
स्वच्छन्दवादाहवबद्धशूरः नानाविधानामगतिकलानाम् न चापि तीर्थेषु कृतावतारः ध्रुवम् तवानाथ परिग्रहायाः नवम् नवम् पात्रमहम् दयायाः अकम्पनीयान्यपनीतिभेदैः अलङ्कृशीरन् हृदयम् मदीयम् शङ्काकलङ्कापहमोज्ज्वलानि तत्त्वानि संयञ्चि तव प्रसादात् व्याख्यामुद्राम् करसरसिजैः पुस्तकम् शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्मा आविर्भूयादनगमहिमा मानसे वागधीशः व्याख्यामुद्राम् करसरसिजैः पुस्तकम् शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्मा आविर्भूयादनगमहिमा मानसे वागधीशः वागर्थसिद्धिहेतोः पठतः यग्रीवसंस्तुतिम् भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेता वागर्थसिद्धिहेतोः पठतः यग्रीवसंस्तुतिम् भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेता कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीदशावतारस्तोत्रम् श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि देवो न शुभमातनोतु दशधा निर्वर्तयन् भूमिका रङ्गे धामनि लब्धनिर्भररसैरध्यक्षितो बाबुकैः यद्भावेषु पृथग्विधेष्वनुगुणान् भावान् स्वयम् बिभ्रति यद्धर्मैरिह धर्मिणि विहरते नानाकृतिर्नायिका देवो न शुभमातनोतु दशधा निर्वर्तयन् भूमिका रङ्गे धामनि लब्धनिर्भररसैरध्यक्षितो बाबुकैः यद्भावेषु पृथग्विधेष्वनुगुणान् भावान् स्वयम् बिभ्रति यद्धर्मैरिह धर्मिणि विहरते नानाकृतिर्नायिका निर्मग्नश्रुतिजालमार्गणदशादत्तक्षणैर्वीक्षणैः अन्तस्तन्वदिवारविन्दगहनान्यौदन्वतीनामपाम् निष्प्रत्यूहतरङ्गरिङ्गणमितः प्रत्यूढपातश्चटा दोलारोह सतोहणम् भगवतो मास्यम् वपुः पातु नः अव्यासुर्भुवनत्रयी मणिभृतम् कण्डूयणैरद्रिणा निद्राणस्य परस्य कूर्मवपुषो निःश्वासवातोर्मयः यद्विक्षेपणसंस्कृतो दधिपयः प्रेङ्कोणपर्यङ्किका नित्यारोहणनिर्वृतो विहरते देवः सहैव श्रिया गोपायेदनिशम् जगन्ति गुहना गोत्री पवित्रीकृत ब्रह्माण्डप्रलयोर्मिघोषगुरुभिर्गोणारवैर्गुर्गुरैः यद्दंष्ट्राङ्कुरघोटिघाटघटना निष्कम्ब नित्यस्थितिः
ब्रह्मस्तम्बमसौ दशो भगवती मुस्तेव विश्वम्भरा प्रत्यादिष्टपुरातनब्रहरणग्रामः क्षणम् पाणिजैः अव्यात्रीणि जगन्त्यकुण्ठमहिमा वैकुण्ठकण्ठीरवः यत्प्रादुर्भवनादवन्द्यजठरा यादृच्छिकात्वे दशाम् या काचित् सहसा महासुरगृहस्थूना पिता मह्यभूत् व्रीडाविद्धवदान्यदानवयशो नासीरधाटी भटः त्रय्यक्षम् मकुटम् पुनन्नवतु नस्त्रैविक्रमो विक्रमः यत्प्रस्तावसमुच्छ्रितध्वजपटी वृत्तान्तसिद्धान्तिभिः श्रोतोभिः सुरसिन्दुरष्टसुदिशा सौदेषु दोधूयत् क्रोधाग्निम् जमदग्निपीडनभवम् सन्दर्पयिष्यन् क्रमात् अक्षत्रामिघ सन्ततक्षय इमाम् त्रिः सप्त कृत्वः क्षितिम् तत्त्वा कर्मणि दक्षिणाम् क्वचनतामास्कन्द्य सिन्धुम् वसन् अब्रह्मण्यमपाकरोतु भगवान् आब्रह्मकीटम् मुनिः पारावारपयो विशोषणकला पारीनकालानल ज्वालाजालविहारहारिविशिखव्यापारघोरक्रमः सर्वावस्थसकृत्प्रपन्न जनता संरक्षणैकव्रती धर्मो विग्रहवानधर्मविरतिम् धन्वी शतन्वीतनः पत्कक्कौरवपट्टणप्रभृतयः प्रास्तप्रलम्बादयः तालाङ्कस्य तथा विधा विभृतयस्तन्वन्तु भद्राणि नः क्षीरम् शर्करयेव याभिरभृतग्भूताः प्रभूतैर्गुणैः आकौमारकमश्वदन्त जगते कृष्णस्य ताक्केलयः नाथायैव नमः पदम् भवतु नश्चित्रैश्चरित्रक्रमैः भूयोभिर्भुवनान्यमुनिगुहना गोपाय गोपायते काळिन्दीरसिकाय काळियपणिस्पारस्पटा वाटिका रङ्गोत्सङ्गविशङ्कचङ्क्रमधुरा पर्याय चर्यायते भाविन्यादशया भवन्निघ भवध्वंसाय न कल्पता कल्की विष्णुयशश्रुतः कलिकथा कालुष्यकूलङ्कषः निःशेषक्षतकण्टके क्षितितले धाराजलौघैर्ध्रुवम् धर्मम् कार्तयुहम् प्ररोहयति यन्निस्त्रिंशधाराधरः इच्छामि न विहारकच्छपमहापोत्रिम् यदृच्छाहरे रक्षावामनरोषरामकरुणा काकुत्स्थहेलाहरिन् क्रीडावल्लवकल्गवाहनदशा कल्किन्निधिप्रत्यहम् जल्पन्तः पुरुषाः पुनन्ति भुवनम् पुण्यौघपण्यापणाः इच्छामि न विहारकच्छपमहापोत्रिम् यदृच्छाहरे रक्षावामनरोषरामकरुणा काकुत्स्थहेलाहरिन् क्रीडावल्लवकल्गवाहनदशा कल्किन्निधिप्रत्यहम् जल्पन्तः पुरुषाः पुनन्ति भुवनम् पुण्यौघपण्यापणाः विद्योदन्वति वेङ्कटेश्वरकवौ जातम् जगन्मङ्गलम् देवेशस्य दशावतारविषयम् स्तोत्रम् विवक्षेतयः वक्त्रे तस्य सरस्वती बहुमुखी भक्तिः परामानसे शुद्धिः कापि तनौ दिशासु दशसु ख्यातिः शुभाजृम्भते विद्योदन्वति वेङ्कटेश्वरकवौ जातम् जगन्मङ्गलम् देवेशस्य दशावतारविषयम् स्तोत्रम् विवक्षेतयः
वक्त्रे तस्य सरस्वती बहुमुखी भक्तिः परा मानसे शुद्धिः कापि तनौ दिशाशु दशसु ख्यातिः शुभा जृम्भते कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेङ्कटेशाय वेदान्त गुरवे नमः। श्रीस्तुतिः श्रीमान् वेङ्कटनाथार्य कवितार्किक केसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि मानातीतप्रथितविभवां मङ्गलं मङ्गलानां वक्षः पीठीं मधुविजयिनो भूषयन्तीं स्वकान्त्या प्रत्यक्षानुश्रविकमहिमप्रार्थिनीनां प्रजानां श्रेयो मूर्तिं श्रियमशरणस्त्वां शरण्यां प्रपद्ये आविर्भावकलशजलधावध्वरे वापि यस्याः स्थानं यस्याः सरसिजवलं विष्णुवक्षस्थलं वा भूमा यस्या भुवनमखिलं देवि दिव्यं पदं वा स्तोहप्रज्ञैरनवधिगुणास्तूयसे सा कथं त्वम् स्तोतव्यत्वं दिशति भवती देहिभिस्तूयमाना त्वामेव त्वामनितरगतिस्तोतुमाशं समानः सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयम् सेवापेक्षा तव चरणयो श्रेयसे कस्य न स्यात् यत्सङ्कल्पाद्भवति कमले यत्र देहिन्यमीषा जन्मस्थेम प्रणयरचना जङ्गमा जङ्गमाना तत्कल्याणं किमपि यमिनामेकलक्ष्यं समाधौ पूर्णं तेजस्फुरति भवति पादलाक्षारसाङ्कम् निष्प्रत्यूह प्रणयघटितं देवि नित्यानपायम् विष्णुस्त्वं चेत्यनवधिगुणं द्वन्द्वमन्योन्यलक्ष्यम् शेषश्चित्तं विमलमनसां मौलयश्च श्रुतीनां सम्पद्यन्ते विहरणविधौ यस्य शय्या विशेषाः उद्देश्य त्वं जननि भजतो रुज्जितो बाधिगन्धम् प्रत्यग्रूपे हविषि युवयोरेकशेषित्वयोगात् पद्मे पत्युस्तव च निगमैर्नित्यमन्विष्यमाणः नावच्छेदं भजति महिमानर्थयन्मानसं नः पश्यन्तीषु श्रुतिषु परितः सूरिबृन्देन सार्धम् मध्ये कृत्य त्रिगुणफलकं निर्मितस्थानभेदम् विश्वाधीशप्रणयिनि सदा विभ्रमद्यूतवृत्तौ ब्रह्मेशाद्या दधति युवयो रक्षसारप्रचारम् अस्येशाना त्वमसि जगतः संश्रयन्ति मुकुन्दम् लक्ष्मीः पद्मा जलधितनया विष्णुपत्नीन्दिरेति यन्नामानि श्रुतिपरिपणान्येवमावर्तयन्तः नावर्तन्ते दुरितपवनप्रेरिते जन्मचक्रे त्वामेवाहुः कतिचिदपरे त्वत्प्रियं लोकनाथम् किं तैरन्तःकलहमलिनैः किञ्चिदुत्तीर्यमग्नैः त्वत्सम्प्रीत्यै विहरति हरो सम्मुखीनां श्रुतीनां भावारूढौ भगवति युवां दम्पती दैवतं नः आपन्नार्तिप्रशमनविधौ बद्धदीक्षस्य विष्णोः आचख्युस्त्वां प्रियसहचरीमैकमद्योपपन्नाम् प्रादुर्भावैरपि समतनुप्राध्वमन्वीयसे त्वम् दूरोक्षिप्तैरिव मधुरता दुग्धराशेस्तरङ्गैः धत्ते शोभामरिमरकते तावकी मूर्तिराध्या तन्वीतुङ्गस्तनभरनता तप्तजाम्बूनताभा
यस्याम् गच्छन्त्युदय विलयैर्नित्यमानन्द सिन्धौ इच्छा वेगोल्लसितलहरी विभ्रमम् व्यक्तयस्ते आसंसारम् विततमखिलम् वाङ्मयम् यद्विभूतिः यद्ब्रूभङ्गात् कुसुमदनुषः किम् करो मेरुधन् वा यस्याम् नित्यम् नयनशतकैरेकलक्ष्यो महेन्द्रः पद्मे तासाम् परिणतिरसौ भावलेशैस्त्वदीयैः अग्रे भर्तुः सरसिजमये भद्रपीठे निषण्णा अम्बोराशेरधिगतसुधा सम्प्रवादुत्थिताम् त्वा पुष्पासारस्थगितभुवनैः पुष्कलावर्तकाद्यैः क्लृप्तारम्भाः कनककलशैरभ्यषिञ्चन् गजेन्द्राः आलोक्यत्वामृतसहजे विष्णुभक्षस्थलस्ताम् शापाक्रान्ताः शरणमघमन् सावरोधा सुरेन्द्राः लब्ध्वा भूयस्त्रिभुवनमिदम् लक्षितम् त्वत्कटाक्षैः सर्वाकारस्थिरसमुदयाम् सम्पदम् निर्विशन्ति आर्त्रत्राणौ व्रतभिरमृतासारनीलाम्बुवाहैः अम्बोजानामुषशिमिषतामन्तरङ्गैरपाङ्गैः यस्याम् यस्याम् दिशि विहरते देवि दृष्टिस्त्वदीया तस्याम् तस्यामहमहमिकाम् स्तम्बते सम्पदोगाः योगारम्भत्वरितमनसो युष्मदैकान्त्ययुक्तम् धर्मम् प्राप्तुम् प्रथममिहये धारयन्ते धनाया तेषाम् भूमे धनपति गृहादम्बरादम्बुदेर्वा धारा निर्यान्त्यधिगमधिगम् वाञ्छितानाम् वसूनाम् श्रेयस्कामाः कमलनिलये चित्रमाम्नाय वाचा चूडापीडम् तव पदयुगम् चेतसा धारयन्तः छत्रश्चाया सुभगशिरसश्चामरस्मेरपार्श्वाः श्लाघाशब्दश्रवणमुदिताश्रग्विनः सञ्चरन्ति ऊरीकर्तुम् कुशलमखिलम् जेतुमादीनरातीन् दूरीकर्तुम् दुरितनिवहम् त्यक्तुमाद्यामविद्या अम्बस्तम्भावधिगजननग्रामसीमान्तरेका आलम्बन्ते विमलमनसो विष्णुकान्ते दयान्ते जाताकाङ्क्षा जननि युवयोरेकसेवाधिकारे मायालीडम् विभवमखिलम् मन्यमानास्तृणाय प्रीत्यै विष्णोस्तव च कृतिनः प्रीतिमन्तो भजन्ते वेलाभङ्गप्रशमनफलम् वैदिकम् धर्मसेतुम् सेवे देवि त्रिदशमहिला मौळिमालार्चितम् ते सिद्धिक्षेत्रम् शमितविपदाम् सम्पदाम् पादपद्मम् यस्मिन्नीशन्नमितशिरसो यापयित्वा शरीरम् वर्तिष्यन्ते वितमसि पदे वासुदेवस्य धन्याः सानुप्रासप्रकटितदयैः सान्द्रवात्सल्यदिग्धैः अम्बस्निग्धैरमृतलघरी लब्ध च ब्रह्मचर्यैः घर्मे तापत्रय विरचिते गाढतप्तम् क्षणम् मा आकिञ्चन्यग्लपितमनघैरार्द्रयेताः कटाक्षैः सम्पद्यन्ते भवभयतमी भानवस्त्वत्प्रसादात् भावाः सर्वे भगवति हरौ भक्तिमुद्वेलयन्तः याचे किम् त्वामहमिघयतः शीतलोदारशीला भूयो भूयो दिशसि महताम् मङ्गलानाम् प्रबन्धान् माता देवि त्वमसि भगवान् वासुदेव पिता मे जातः सोऽहम् जननि युवयोरेकलक्ष्यम् दयायाः
दत्तो युष्मत्परिजनतया देशिकैरप्यतस्त्वम् किं ते भूय प्रियमिति किल स्मेरवक्त्रा विभासि कल्याणानामविकलनिधि कापि कारुण्यसीमा नित्यामोदा निगमवचसाम् मौळिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्ताम् सदा मे सैषा देवी सकलभुवन प्रार्थना कामधेनुः कल्याणानामविकलनिधि कापि कारुण्यसीमा नित्यामोदा निगमवचसाम् मौळिमन्दारमाला सम्पद्दिव्या मधुविजयिनः सन्निधत्ताम् सदा मे सैषा देवी सकलभुवन प्रार्थना कामधेनुः उपचितगुरुभक्तेरुत्थितम् वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानम् प्रजाना सरसिजनिलयाया स्तोत्रमेतत्पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति उपचितगुरुभक्तेरुत्थितम् वेङ्कटेशात् कलिकलुषनिवृत्त्यै कल्पमानम् प्रजाना सरसिजनिलयाया स्तोत्रमेतत्पठन्तः सकलकुशलसीमाः सार्वभौमा भवन्ति कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीकामासिकाष्टकम् श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिव सञ्जीयात् कश्चिदद्भुतकेसरी श्रुतीनामुत्तरम् भागम् वेगवत्याश्च दक्षिणम् कामादधिव सञ्जीयात् कश्चिदद्भुतकेसरी तपनेन्द्वग्निनयनः तापानपचिनोतु नः तापनीयरहस्यानाम् सारः कामासिका हरिः आकण्डमाधिपुरुषम् कण्ठीरवमुपरि कुण्ठितारातिम् वेगोपकण्ठशङ्कात् विमुक्तवैकुण्ठबहुमतिमुपासे बन्धुमखिलस्य जन्तोः बन्धुरपरियङ्कबन्धरमणीयम् विषमविलोचनमीडे वेगवती पुलिनकेळिनरसिंहम् स्वस्थानेषु मरुद्गणान् नियमयन् स्वाधीन सर्वेन्द्रियः पर्यङ्कस्थिरधारणा प्रकटित प्रत्यङ्मुखावस्थितिः प्रायेण प्रणिपे दुषाम् प्रभुरसौ योगम् निजम् शिक्षयन् कामानातनुदादशेष जगताम् कामासिका केसरी विघस्वरनगस्वरुक्षतहिरण्यवक्षस्थली निरर्गणविनिर्गणद्रुधिरसिन्धुसन्ध्यायिताः अवन्तु मदनासिका मनुजपञ्चवक्त्रस्य मा अहम् प्रथमिकामितः प्रकटिता हवाबाहवः शटापटलभीषणे सरबसाट्टहासोद्भटे स्फुरस्कृधि परिस्फुटद्भ्रुगुटिकेऽपि वक्त्रे कृते कृपाकपटकेसरिन्दनुजडिम्भदत्तस्तना सरोजसदृशा दृशा व्यतिभिषज्यते व्यज्यते त्वयि रक्षतिरक्षकैः किमन्यैः त्वयि चारक्षतिरक्षकैः किमन्यैः इति निश्चितधीश्रयामि नित्यम् दृहरे वेहवती तटाश्रयम् त्वाम्
त्वयि रक्षति रक्षकैः किमन्यैः त्वयि च रक्षति रक्षकैः किमन्यैः इति निश्चितधीश्रयामि नित्यम् नृगरे वेघवती तटाश्रयम् त्वाम् इत्तम् स्तुतः सकृदिहाष्टभिरेषपद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामाशिका नरहरिर्वितनोतु कामान् इत्तम् स्तुतः सकृदिहाष्टभिरेषपद्यैः श्रीवेङ्कटेशरचितैस्त्रिदशेन्द्रवन्द्यः दुर्दान्तघोरदुरितद्विरदेन्द्रभेदी कामाशिका नरहरिर्वितनोतु कामान् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमहावीरवैभवम् जयत्याश्रुतसन्त्रासद्वान्तविद्वंसनोदयः प्रभावान् सीतया देव्या परमः व्योमभास्करः जयत्याश्रुतसन्त्रासद्वान्तविद्वंसनोदयः प्रभावान् सीतया देव्या परमौ व्योमभास्करः जय जय महावीर महाधीरधौरेयाः देवासुरसमरसमजसमुदितनिखिलनिर्जरनिर्धारित निरवधिकमाहात्म्याः दशवदनदमितदैवतपरिणदभ्यर्थित दाशरथिभावाः दिनकरकुलकमलदिवाकराः द्विटदधिपतिरणसहचरणचतुरदशरथ चरमरण विमोचना कोशलसुता कुमारभावकञ्चुकित कारणाकारा कौमारकेळिगोपायित कौशिकाध्वरा रणाध्वर दुर्जभव्य दिव्यास्त्र बृन्दवन्दिता प्रणतजन विमत विमतन दुर्ललित दोल्ललिता तनुतर विशिख विताडन विघटित विशरारुशरारु ताटका ताटकेया जटकिरण सकलधर जटिल नटपति मकुटतट नटनपटु विबुध सरित दिबगुळ मधुकळन ललित पदनळिन रजपुपमृदित निजवृजिन जगदुबल तनुरुचिर परममुनिवर युवतिनुता कुशिकसुत कथित विधित नव विविध कथा मैथिलनगर सुलोचनालोचन चकोरचन्द्र खण्डपरशुकोदण्ड प्रकाण्ड खण्डन शौण्डभुजदण्ड चण्डकर किरण मण्डल बोधित पुण्डरीकवन रुचि लोचना मोचित जनक हृदय शङ्कातङ्का परिहृत निखिल नरपतिवरण जनक द्रुकितु कुचतट विगरण समुचित करतला शतकोटि शतगुण कठिन परसुधर मुनिवर करधृत दुरवन मत मणिज धनुराकर्षण प्रकाशित पारमेष्ट्या क्रतुहर शिखरि कन्तुक विहृत्युन्मुख जगत रुन्दुत जित हरि दन्त दन्तु रोदन्त दशवदन दमन कुशल दश शत भुज मुख नृपति कुल रुधिर जरभर भरित पृथुतर तटाकतर्पित पृथुक भृगुपति सुगति विगति करनत परिढिषु परिघा अनृत भय मुषित हृदय पितृवचन पालन प्रतिज्ञावज्ञात यौवराज्या निषाद राज सौहृद सूचित सौशील्य सागरा भरद्वाज शासन परिगृहीत विचित्र चित्रकूट गिरि कटक तट रम्यावसथा अनन्य शासनीया प्रणत भरत मकुट तट सुघटित पादुकाग्रिजाभिषेक निर्वर्तित सर्वलोकयोगक्षेम पिशित रुति विहित दुरित बलमथन तनय बलिभुगनुगति सर्वशयन तृणशकल परिपतन भज चकित सकल सुरमुनिवर बहुमत महास्त्र सामर्थ्या द्रुहिण हर बलमथन दुरारक्ष सरलक्षा दण्डकातपोवन जङ्गम पारिजाता विराधहरिण शार्दूला बुळुलुत बहुफल मककळम रजनिचरम
मृग मृगजारंभ संभृत क्षीरमृदनुरोध त्रिशिर शिस्त्रितयतिमिर निरासवासरकरा दूषण जल निधि शोषण तोषित ऋषिगण घोषित विजय घोषणा खरतर खरतरु खंडन चंड पवना दिसप्त रक्षस सहस्त नलवण विलोलन महाकलभा असहाय शूरा अनपाय साहसा महित महामृत दर्शन मुदित मैथिले दृढ़तर परिरंभण विभव विरोपित विकट वीरव्रणा मारीच माया मृग चर्म परिकर्मित निर्भर दर्भास्तरना विक्रम यशोलाभ विक्रीत जीवित गृध्र राज देख दिधक्षा लक्षित भक्त जन दाक्षिण्या कल्पित विबुद भाव कबंदाभिनंदिता अवंद्य मगिम मुनि जन भजन मुठित हृदय कलुष शबरी मोक्ष साक्षी भूता प्रभंजन तनज भावुक भाषित रंजित हृदय तरणि सुत शरणागति परतंत्रीकृत स्वातंत्र्या दृढ़ घटित कैलास कोटि विकट दुंदुभि कंकालकूट दूर विक्षेप दक्ष दक्षिणेधर पादांगुष्टधर चरण विश्वस्त सुहृताशया अतिपृतुल बहुविटपि गिरिधरणि विवर युगपदुदय विवृत चित्रपुंक वैचित्र्या विपुल भुज शैल मूल निपिड निपेडित रावण रण रणक जनक चतुर्दधि विगरण चतुर कपिकुलपति हृदय विशाल शिलातल दारण दारुण शिली मुखा अपार पारावार परिखा परिवृत परपुर परिहृत दव दगन जवन पवन भव कपिवर परिष्वंग भावित सर्वस्वदाना विमत सहोदर रक्ष परिग्रह विसंवादि विविध सचिव विप्रलंभ समज संभ्रंभ समुज्जृंभित सर्वेश्वर भावा सकृत् प्रपन्न जन संरक्षण दीक्षिता वीर सत्यौरता प्रतिशयन भूमिका भूषित पयोधिपुलिना प्रलय शिखि परुष विशिक शिका शोषिता कूपार वारिपुरा प्रबल रिपु कलह कुतुक चटुल कपिकुल करतल तूलित हृदय गिरि निकर साधित सेतु पथ सीमा सीमंतित समुद्रा द्रुदकदितरु मृग वरूथिनी विरुद्ध लंकावरोध वेपथुलास्य लीलोपदेश देशिक धनुर्जाघोष गगन चर कनक गिरि गरिम धर निगम मय निज गरुड गरुद निल लवगलित विषवदन शर कदना अकृत चरवण चरण करण वैलक्ष कूणिताक्ष बहुविध रक्षो बलाध्यक्ष वक्ष कवाट पाटन पटिम साटोप कोपावलेप कटुरट तट निठंकृति चटुल कटोर कार्मुका विशंकट विशिक विताडन विघटित मकुट विक्वल विश्रवस्तनज विश्रम समज विश्राणन विख्यात विक्रम कुंभकर्ण कुलगिरि विदलन दंभोलिभूत निश्शंक कंक पत्र अभिचरण कुतवह परिचरण विगढ़न सरभस परिपत दपरिमित कपिबल जलधि लहरि कलकल रव कुपित मघवजिद विघनन कृत नुज साक्षिक राक्षस द्वंद्व युद्धा अप्रतिद्वंद्व पौरुषा त्र्यंबक समधिक घोरास्त्राडंबरा सारथि हृतरथ सत्रप शात्रव सत्यापित प्रताप शितशर कृतलवर्ण दश मुख मुख दशक निपदन पुनरुदय दरगणित जनित दर तरल हरिह जन जन ललिन वन रुचि खचित खतल निपतित सुरतरु कुसुम वितति सुरभित रथ पत अखिल जगदधिक भुज बल वर बल दश लपन लपन दशक लवन जनित कदन परवश रजनिचर युवति विलपन वचन सम विषज निगम शिखर निकर मुखर मुख मुनिवर परिपणित अभिकत शतमक हुतपक पितृपति निर्वृति वरुण भवन धनद गिरीश प्रमुख सुरपति नुदि मुदिता अमित मति विधि विदित कथित निज विभव जलधि पृषत लवा विगत भज विबुध विबोधित वीर शयन शाजित वानर पृत नौघा सुसमज विघटित सुगढ़ित सहृदय सगधर्मचारिणीका विभीषण वशंवदी कृत लंकैश्वरिजा निष्पन्न कृत्या खपुष्पित रिपु पक्षा पुष्पक रभस गति गोष्पति कृत गगनार्णवा प्रतिज्ञार्णवतरण कृत क्षण भरत मनोरथ संहित सिंहासनाधिरूढ़ स्वामिन् राघव सिंह
हाटक गिरी कटक लटक पाद पीठ निकट तट पर्लुटित निखिल नृपति किरीट कोटि विविध मणिगण किरण निकरणी राजित चरण राजीवा दिव्य भौमाजोद्याधिदेवता पितृवध कुपित परशुधर मुनि विहित नृपहरण कदन पूर्व काल प्रभव शतगुण प्रतिष्ठापित धार्मिक राजवंशा शुभचरित रत भरत खर्वित गर्व गंधर्व यूथ गीत विजय गाथा शता शासित मधुसुत शत्रुघ्न सेविता कुशलव परिगृहीत कुल गाथा विशेषा विधिवश परिणम दमर भणिति कविवर रचित निज चरित निबंधन निशमन निर्वृता सर्वजन सम्मानिता पुनरुपस्थापित विमानवर विश्रानन प्रीणित वैश्रवण विश्रावित यशः प्रपञ्चा पञ्चदापन्न मुनिकुमार सञ्जीवनामृता त्रेतायुग प्रवर्तित कार्तयुग वृत्तान्ता अविकल भगुसुवर्ण हजमख सहस्र निर्वहण निर्वर्तित निज वर्णाश्रम धर्म सर्वकर्म समाराध्य सनातन धर्म साकेत जनपद जनिधनिक जंकमत दितर जंतु जात दिव्य गति दान दर्शित नित्य निस्सीम वैभव भवत पनतापित भक्त जन भद्र राम श्री राम भद्र नमस्ते पुनस्ते नमः श्री राम भद्र नमस्ते पुनस्ते नमः चतुर्मुखेश्वर मुखैः पुत्रपौत्रादिशालिने नमः सीता समेताय रामाय गृहमेधिने चतुर्मुखेश्वर मुखैः पुत्रपौत्रादिशालिने नमः सीता समेताय रामाय गृहमेधिने कविकथक सिंहकथितं कठोर सुकुमार कुम्भगंभीरम् भवभय भेषज मे तत्पठत महावीर वैभवं सुधियः कवि कथक सिंह कथितं कठोर सुकुमार कुम्भगम्भीरम् भवभय भेषज मे तत्पठत महावीर वैभवं सुधियः कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः। श्री गोपाल विंशतिः श्रीमान् वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदि वंदे वृंदावनचरं पल्लवी जनपल्लभं जयंती संभवं धाम वैजयंती विभूषणं वंदे वृंदावनचरं वल्लवीजनवल्लभं जयंती संभवं धाम वैजयंती विभूषणं वाचं निजांकरसिकां प्रसमीक्षमाणः वक्त्रारविन्दविनिवेशितपाञ्चजन्यः वर्णत्रिकोणरुचिरे वरपुंडरीके बद्धासनो जयति वल्लवचक्रवर्ती आम्नाय गन्धिरुदितस्फुरितादरोष्टम् आस्राविलेक्षणमनुक्षणमन्दहासम् गोपालडिम्भवपुषं गुहनाजनन्याः प्राणस्तनन्धयमवैमि परं पुमांसम् आविर्भवस्त्वलिभृताभरणं पुरस्तात् आकुञ्चितैकचरणं निभृतान्यपादम् दध्नानिमन्थमुकरेण निबद्धतालम् नाथस्य नन्दभवने नवनीतनाट्यम् हर्तुं कुम्भे विनिहितकरस्वादुहय्यङ्गवीनम् दृष्ट्वा दामग्रहणचटुलां मातरं जातरोषा पायादीशत्प्रचलितपदो नापगच्छन्नतिष्ठन् मिथ्या गोपः सपदि नयने मीलयन् विश्वगोप्ता व्रजयोषितपाङ्गवेदनीयम् मधुरा भाग्यमनन्यभोग्यमीडे वसुदेव वधूस्तनन्दजं तत् किमपि ब्रह्म किशोरभावदृश्यम् परिवर्तितकन्धरं भयेन स्मितपुल्लादरपल्लवं स्मरामि
विटपित्व निराशकं कयोश्चित् विपुलो लोकलकर्षकं कुमारं निकटेषु निशामयामि नित्यं निगमान्तैरधुनापि मृग्यमानं यमलार्जुन दृष्टबालकेलिं यमुना साक्षिक यौवनं युवानं पदवी मदवीयसीं विमुक्तेः अटवी सम्पदमम्बुवाहयन्ती अरुणाधरसाभिलाषवंशा करुणां कारणमानुषीं भजामि अनिमेष निषेवणीयमक्ष्णोः अजहद्यौवनमाविरस्तु चित्ते कलहायितकुन्दलं कलापैः करुणोन्मादकविभ्रमं महो मे अनुयायि मनोज्ञवंशनाडैः अवतु स्पर्शितवल्लवी विमोहैः अनघस्मितशीतलैरसौ माम् अनुकम्पासरितम्बुजैरपाङ्गैः अधराहितचारुवंशनाडाः मकुटालम्बिमयूरपिञ्चमालाः हरिनीलशिलाविभङ्गनीलाः प्रतिभाः सन्तु ममान्तिमप्रयाणे अखिलानवलोकयामि कालान् महिलाधीनभुजान्तरस्य यूनः अभिलाषपदं व्रजाङ्गनानाम् अभिलापक्रमदूरमाभिरूप्यम् हृदि मुग्धशिखण्डमण्डनः लिखितः केन ममैष शिल्पिना मदनातुरवल्लवाङ्गना वदनाम्भोजदिवाकरो युवा महसे महिताय मौळिना विनतेनाञ्जलिमञ्जनत्विषे कलयामि विमुग्धवल्लवी वलया भाषितमञ्जुवेणवे जयति ललितवृत्तिं शिक्षितो वल्लवीनां शिथिलवलयशिञ्जाशीतलैर्हस्तताळैः अखिलभुवनरक्षागोपवेशस्य विष्णोः अधरमणिसुधायामंशवान् वंशनाडः चित्राकल्पश्रवसि कलयन्लाङ्गलीकर्णपूरम् बर्होत्तं सस्फुरितचिकुरो बन्धुजीवं दधानः गुञ्जाबद्धमुरसिरळितां धारयन् हारयष्टिम् गोपस्त्रीणां जयति कितवः कोऽपि कौमारहारी लीलायष्टिं करकिसलये दक्षिणे न्यस्य धन्याम् अंसे देव्याः पुळकरुचिरे सन्निविष्टान्यबाहु मेघश्यामो जयति ललितो मेखला दत्तवेणुः कुञ्जापीडस्फुरितचिकुरो गोपकन्या भुजङ्गः प्रत्यालीडस्थितिमधिगतां प्राप्तगाढाङ्गपाळिम् पश्चादीशन्मिलितनयनां प्रेयसीं प्रेक्षमाणः भस्त्रायन्त्रप्रणिहितकरो भक्तजीवातुरव्यात् वारिक्रीडानिबिडवसनो वल्लवी वल्लभो नः वासो हृत्वा दिनकरसुधा सन्निधौ वल्लवीनाम् लीलास्मेरो जयति ललितामास्थितकुन्दशाखाम् सौव्रीडाभिस्तदनुवचनेताभिरभ्यर्थ्यमाने कामी कश्चित् करकमलयोरञ्जलिं याचमानः वासो हृत्वा दिनकरसुता सन्निधौ वल्लवीना लीलास्मेरो जयति ललितामास्थितकुन्दशाखा सौव्रीडाभिस्तदनुवसनेताभिरभ्यर्थ्यमाने कामी कश्चित् करकमलयोरञ्जलिं याचमानः इत्यनन्यमनसा विनिर्मिता वेङ्कटेशकविना स्तुतिं पठन् दिव्यवेणुरसिकं समीक्षते दैवतं किमपि यौवतप्रियम् इत्यनन्यमनसा विनिर्मिता
वेङ्कटेश कविना स्तुतिम् पठन् दिव्यवेणुरसिकम् समीक्षते दैवतम् किमपि यौवत प्रियम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीगोदास्तुतिः श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि श्रीविष्णुचित्तकुलनन्दनकल्पवल्ली श्रीरङ्गराजहरिचन्दनयोगदृश्या साक्षात् क्षमाम् करुणया कमलामिवान्या गोदामनन्यशरणः शरणम् प्रपद्ये श्रीविष्णुचित्तकुलनन्दनकल्पवल्ली श्रीरङ्गराजहरिचन्दनयोगदृश्या साक्षात् क्षमाम् करुणया कमलामिवान्या गोदामनन्यशरणः शरणम् प्रपद्ये वैदेशिकश्रुतिगिरामपि भूयसीनाम् वर्णेषु मातिमहिमा नहिमा दृशाम् ते इत्थम् विदम् तमपि माम् सहसैव गोदे मौनद्रुहो मुखरयन्ति गुणास्त्वदीयाः त्वत्प्रेयसश्रवणयोरमृतायमानाम् तुल्याम् त्वदीयमणिनो पुरसिञ्चितानाम् गोदे त्वमेव जननि त्वदभीष्टवार्हा वाचम् प्रसन्नमधुराम् मम संविधेहि कृष्णान्वयेन दधतीम् यमुनानुभावम् तीर्थैर्यदावदवगाह्य सरस्वतीम् ते गोदेविकस्वरधियाम् भवती कटाक्षात् वाचः स्फुरन्ति मकरन्दमुचकवीनाम् अस्मादृशामपकृतौ चिरदीक्षितानाम् अह्नाय देवि दयते यदसौ मुकुन्दः तन्निश्चितम् नियमितस्तव मौलिदाम्ना तन्त्रीनिनादमधुरैश्च गिराम् निकुम्भैः शोणाधरेऽपि कुचयोरपि तुङ्गभद्रा वाचाम् प्रवाहनिवहेऽपि सरस्वती त्वम् अप्राकृतैरपि रसैर्विरजा स्वभावात् गोदापि देवि कमितुर्ननु नर्मदासि वल्मीकतश्रवणतो वसुधात्मनस्ते जातो बभूव स मुनिः कविसार्वभौमः गोदे किमद्भुतमिदम् यदमीस्वदन्ते वक्त्रारविन्दमकरन्दनिभाः प्रबन्धाः भोक्तुम् तव प्रियतमम् भवतीव गोदे भक्तिन्निजाम् प्रणयभावनया गृणन्तः उच्चावशैर्विरहसङ्गमजैरुदन्तैः शृङ्गारयन्ति हृदयम् गुरवस्त्वदीयाः मातः समुद्धितवतीमधिविष्णुचित्तम् विश्वोपजीव्यममृतम् वचसा दुहाना तापच्छिदम् हिमरुचेरिव मूर्तिमन्या सन्तः पयोदिदुहितुः सहजाम् विदुस्त्वा तातस्तु ते मधुभितस्तुतिलेशव स्यात् कर्णामृतैः श्रुतिशतैरनवाप्तपूर्वम् त्वन्मौळिगन्धसुभगामुपहृत्यमाला लेभे महत्तरपदानुगुणम् प्रसादम् दिग्दक्षिणापि परिपक्त्रिमपुण्यलभ्यात् सर्वोत्तरा भवति देवि तवावतारात् यत्रैव रङ्गपतिना बहुमानपूर्वम् निद्राळुनापि नियतम् निहिताः कटाक्षाः
प्रायेन देवि भवति व्यपदेशयोगात् गोदावरी जगदिदं वयसा पुनीते यस्यां समेत्य समयेषु चिरं निवासात् भागीरथी प्रभृतयोऽपि भवन्ति पुण्याः नागेशयः सुतनुपक्षिरतः कथं ते जातस्वयं वरपतिः पुरुषः पुराणः एवं विदाः समुचितं प्रणयं भवत्याः सन्दर्शयन्ति परिहासगिरः सखीनाम् त्वद्भुक्तमाल्यसुरभीकृतचारुमौळेः हित्वा भुजान्तरगतामपि वै जयन्ती पत्युस्तवेश्वरिमितः प्रतिघातलोलाः बर्हातपत्ररुचिमारचयन्ति भृङ्गाः आमोदवत्यपि सदा हृदयङ्गमापि राघान्वितापि ललितापि गुणोत्तरापि मौळिश्रजा तव मुकुन्दकिरीटभाजा गोदे भवत्यधरिता खलु वै जयन्ती त्वन्मौळिदामनि विभो शिरसा गृहीते स्वच्छन्दकल्पितसपीतिरसप्रमोदाः मञ्जुस्वना मधुलिहो विदधु स्वयं ते स्वायम्बरं कमपि मङ्गलतूर्यघोषम् विश्वायमानरजसा कमलेन नाभौ वक्षस्थले च कमलास्तनचन्दनेन आमोदितोऽपि निगमैर्विभुरङ्घ्रियुग्मे धत्तेन तेन शिरसा तव मौळिमालाम् चूडापदेन परिगृह्य तवोत्तरीयम् मालामपि त्वदडहैरधिवास्य दत्ता प्रायेण रङ्गपतिरेष बिभर्ति गोदे सौभाग्यसम्पदभिषेकमहाधिकारम् तुङ्गैरकृत्रिमगिरः स्वयमुत्तमाङ्गैः यं सर्वगन्ध इति सादरमुद्वहन्ति आमोदमन्यमधिगच्छति मालिकाभिः सोऽपि त्वदीयकुटिलालकवासिताभिः धन्ये समस्तजगतां पितुरुत्तमाङ्गे त्वन्मौळिमाल्यभरसम्भरणेन भूयः इन्दीवरस्रजमिवातदधि त्वदीयानि आकेकराणि बहुमानविलोकितानि रङ्गेश्वरस्य तव च प्रणयानुबन्धात् अन्योन्यमाल्यपरिवृत्तिमभिष्टुवन्तः वाचालयन्ति वसुधे रसिकास्त्रिलोकी न्यूनाधिकत्वसमताविषयैर्विवादैः दूर्वादळप्रतिमया तव देहकान्त्या गोरोचनारुचिरया च रुचेन्दिरायाः आसीदनुज्झितशिकावळकण्ठशोभम् माङ्गल्यदम् प्रणमताम् मधुवैरिगात्रम् अर्च्यम् समर्च्य निगमैर्निगमप्रसूनैः नाथम् त्वया कमलया च समेयिवांसम् मातश्चिरम् निरविशन् निजमाधिराज्यम् मान्यामनुप्रभृतयोऽपि महीक्षितस्ते आर्द्रापराधिनिजनेऽप्यभिरक्षणार्थम् रङ्गेश्वरस्य रमया विनिवेद्यमाने पार्श्वे परत्र भवति यदि तत्र नासीत् प्रायेण देवि वदनम् परिवर्तितम् स्यात् गोदे गुणैरपरयन् प्रणतापराधान् ब्रूक्षेप एव तव भोगरसानुकूलः कर्मानुबन्धिबलदानरतस्य भर्तुः स्वातन्त्र्यदुर्यसनमर्मविदानिदानम् रङ्गे तटिद्गुणवतो रमयैव गोदे
कृष्णाम्बुदस्य घटिताम् कृपया सुवृष्ट्या दौर्गत्य दुर्विष विनाश सुधा नदीम् त्वा सन्तः प्रपद्य शमयन्त्यचिरेण तापान् जातापराधमपि मामनुकम्प्य गोदे गोप्त्री यदि त्वमसि युक्तमिदम् भवत्याः वात्सल्यनिर्भरतया जननी कुमारम् स्तन्येन वर्धयति द्रष्टपयोधरापि शतमकमणिनीलाचारुकल्हारहस्ता स्तनभरनमिताङ्गी सान्द्रवात्सल्यसिन्धुः अडकविनिहिताभिस्रग्भिराकृष्टनाथा विलसदुहृदि गोदा विष्णुचित्तात्मजानः शतमकमणिनीलाचारुकल्हारहस्ता तरभरनमिताङ्गी सान्द्रवात्सल्यसिन्धुः अडकविनिहिताभिस्रग्भिराकृष्टनाथा विलसदुहृदि गोदा विष्णुचित्तात्मजानः इति विकसितभक्तेरुत्थिताम् वेङ्कटेशात् बहुगुणरमणीयाम् वक्ति गोदा स्तुतिम् यः स भवति बहुमान्य श्रीमतो रङ्गभर्तुः चरणकमलसेवाम् शाश्वतीमभ्युपैष्यन् इति विकसितभक्तेरुत्थिताम् वेङ्कटेशात् बहुगुणरमणीयाम् वक्ति गोधा स्तुतिम् यः स भवति बहुमान्य श्रीमतो रङ्गभर्तुः चरणकमलसेवाम् शाश्वतीमभ्युपैष्यन् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीदेशिकमङ्गलम् श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि श्रीमल्लक्ष्मणयोगीन्द्रसिद्धान्तविजयध्वजम् विश्वामित्रकुलोद्भूतम् वरदार्यमहम् भजे सर्वतन्त्रस्वतन्त्राय सिंहाय कविवादिना वेदान्ताचार्यवर्याय वेङ्कटेशाय मङ्गलम् सर्वतन्त्रस्वतन्त्राय सिंहाय कविवादिना वेदान्ताचार्यवर्याय वेङ्कटेशाय मङ्गलम् नभस्यमाशिश्रोणायामवतीर्णाय सूरये विश्वामित्रान्वयायास्तु वेङ्कटेशाय मङ्गलम् पिता यस्यानन्दसूरिः पुण्डरीकाक्षयज्वनः पौत्रो यस्तनयस्तोतारम्भायास्तस्य मङ्गलम् वेङ्कटेशावतारोऽयम् तद्घण्टाम् श्रोत वा भवेत् यतीन्द्राम् शोतवेद्येवम् वितर्क्यायास्तु मङ्गलम् श्रीभाष्यकारः पन्थानमात्मनादर्शितम् पुनः उद्धर्तुमागतो नूनमित्युस्तायास्तु मङ्गलम् यो बाल्ये वरदार्यस्य प्राचार्यस्य पराम् दया अवाप्य वृद्धिम् गमितस्तस्मै योग्याय मङ्गलम् रामानुजार्यादात्रेयान्मातुलाः सकलाः कलाः अवापविंशत्यब्देयस्तस्मै प्राज्ञाय मङ्गलम् श्रुतप्रकाशिका भूमौ येनादौ परिरक्षिता प्रवर्तिता च पात्रेषु तस्मै श्रेष्ठाय मङ्गलम् सांस्कृतिभिर्द्राविडीभिर्बह्वीभिर्कृतिभिर्जनान् यः समुज्जीवयामास तस्मै सेव्याय मङ्गलम् यख्यातिलाभभूयासु विमुखो वैष्णवे जने
क्रयणीय दशाम् प्राप्तस्तस्मै भव्याय मङ्गलम् यस्मादेव मया सर्वं शास्त्रमग्राहिनान्यतः तस्मै वेङ्कटनाथाय मम नाथाय मङ्गलम् पित्रे ब्रह्मोपदेष्ट्रे मे गुरवे दैवताय च प्राप्याय प्रापकायास्तु वेङ्कटेशाय मङ्गलम् पित्रे ब्रह्मोपदेष्ट्रे मे गुरवे दैवताय च प्राप्याय प्रापकायास्तु वेङ्कटेशाय मङ्गलम् यकृतं वरदार्येण वेदान्ताचार्य मङ्गलम् आशास्तेऽनुदिनं सोऽपि भवेन्मङ्गलभाजनम् यकृतं वरदार्येण वेदान्ताचार्य मङ्गलम् आशास्तेऽनुदिनं सोऽपि भवेन्मङ्गलभाजनम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।